नमो वेङ्कटेशाय।
अपश्य अपश्यद पश्यद पश्य अपश्य अपश्यत्तास्ता अपश्यद पश्य अपश्य अपश्यत्ताः अपश्यत्तास्ता अपश्यद पश्यत्ता उपोभता अपश्यद पश्यत्ता उपा ता उपोभतास्ता उपाधत्ता धत्तोपतास्ता उपाधत्ता उपाधत्ता धत्तोपोपाधत्त ततस्ततो धत्तोपोपाधत्त ततः अधत्त ततस्ततो धत्ता धत्त ततो वै वै ततो धत्ता धत्त ततो वै ततस्ततो वा इमामिमां वै ततस्ततो वा इमामिमां वै वा इमान्ननेमां वै वा इमान्न इमान्ननेमामिमान्नाथ्यति नेमामिमान्नाति नाथ्यति नाथ्यदहदहदति नाथ्यदहद् अत्यदहददहदत्यत्यदहद्यद्यदहदत्यत्यदहद्यद् अदहद्यद्यदहददहद्यदपस्य अपस्य यददहददहद्यदपस्याः यदपस्य अपस्य यद्यदपस्य उपदधात्युपदधात्यपस्य यद्यदपस्य उपदधाति अपस्य उपदधात्युपदधात्यपस्य अपस्य उपदधात्यस्य अस्य उपदधात्यपस्य अपस्य उपदधात्यस्य उपदधात्यस्य अस्य उपदधात्युपदधात्यस्य अनतिदाहायानतिदाहायास्य उपदधात्युपदधात्यस्य अनतिदाहाय उपदधातीत्युपदधाति अस्य अनतिदाहायानतिदाहायास्य अस्य अनतिदाहायो वाचो वाचानतिदाहायास्य अस्य अनतिदाहायो वाच अनतिदाहायो वाचो वाचानतिदाहायानतिदाहायो वाचः हो वाचानतिदाहायानतिदाहायो वाचः अनतिदाहायेत्यनतिदाहाय उवाचः हो वाचो वाच हेयमियगो हो वाचो वाच हेयम् हेयमियगोह हेयमदददियगोह हेयमदद् इयमदददियमियमददिदिददियमियमददित् अददिदिददददित्सस इददददित्सः इत्सस इदित्स ब्रह्मणा ब्रह्मणा स इदित्स ब्रह्मणा सब्रह्मणा ब्रह्मणा स ब्रह्मणान्नमन्नं ब्रह्मणा स ब्रह्मणान्नम् ब्रह्मणान्नमन्नं ब्रह्मणा ब्रह्मणान्नयस्य यस्यान्नं ब्रह्मणा ब्रह्मणान्नयस्य अन्नयस्य यस्यान्नमन्नयस्यैता एता यस्यान्नमन्नयस्यैता यस्यैता एता यस्य यस्यैता उपधीयान्ता उपधीयान्ता एता यस्य यस्यैता उपधीयान्तै एता उपधीयान्ता उपधीयान्ता एता एता उपधीयान्तयो य उपधीयान्ता एता एता उपधीयान्तयः उपधीयान्तयो य उपधीयान्ता उपधीयान्तय उभुय उपधीयान्ता उपधीयान्तय उपधीयान्ता इत्युपधीयान्तै य उभुयो य उचचो यो य उच उचच उचैना एनाश्च उचैनाः चैना एनाश्च चैना एवमेवमेनाश्च चैना एवम् एना एवमेवमेना एना एवं वेदद्वेददेवमेना एना एवं वेदद् एवं वेदद्वेददेवमेवं वेददिति वेददेवमेवं वेददिति वेददिति वेदद्वेददिति प्राणभृतः प्राणभृत इति वेदद्वेददिति प्राणभृतः इति प्राणभृतः प्राणभृत इति प्राणभृत उपोपप्राणभृत इति प्राणभृत उप प्राणभृत उपोपप्राणभृतः प्राणभृत उपदधाति दधात्युपप्राणभृतः प्राणभृत उपदधाति प्राणभृत इति प्राणभृतः
उपदधाति दधात्युपोपदधाति रेतसि रेतसि दधात्युपोपदधाति रेतसि दधाति रेतसि रेतसि दधाति दधाति रेतस्येवैव रेतसि दधाति दधाति रेतस्येव रेतस्येवैव रेतसि रेतस्येव प्राणान् प्राणानेव रेतसि रेतस्येव प्राणान् एव प्राणान् प्राणानेवैव प्राणान् दधाति दधाति प्राणानेवैव प्राणान् दधाति प्राणान् दधाति दधाति प्राणान् प्राणान् दधाति तस्मात् तस्मात् दधाति प्राणान् प्राणान् दधाति तस्मात् प्राणानिति प्राणान् दधाति तस्मात् तस्मात् दधाति दधाति तस्मात् वदनु वदन् तस्मात् दधाति दधाति तस्मात् वदन् तस्मात् वदनु वदन् तस्मात् तस्मात् वदन् प्राणन् प्राणनु वदन् तस्मात् तस्मात् वदन् प्राणन् वदन् प्राणन् प्राणनु वदनु वदन् प्राणन् पश्यन् पश्यन् प्राणनु वदनु वदन् प्राणन् पश्यन् प्राणन् पश्यन् पश्यन् प्राणन् प्राणन् पश्यन् शृण्वन् शृण्वन् पश्यन् प्राणन् प्राणन् पश्यन् शृण्वन् प्राणन्निति प्राणन् पश्यन् शृण्वन् शृण्वन् पश्यन् पश्यन् शृण्वन् पशुः पशुः शृण्वन् पश्यन् पश्यन् शृण्वन् पशुः शृण्वन् पशुः पशुः शृण्वन् शृण्वन् पशुर्जायते जायते पशुः शृण्वन् शृण्वन् पशुर्जायते पशुर्जायते जायते पशुः पशुर्जायते यमयं जायते पशुः पशुर्जायते यम् जायते यमयं जायते जायते यं पुरः पुरोऽयं जायते जायते यं पुरः अयं पुरः पुरोऽयमयं पुरो भुवो भुवः पुरोऽयमयं पुरो भुवः पुरो भुवो भुवः पुरः पुरो भुव इति भुवः पुरः पुरो भुव इति ऋतं त्वा सत्येन परिषिञ्जामीति सायं परिषिञ्जति सत्यं वर्तेन परिषिञ्जामीति प्रातः अग्निर्वाऋतम् असावादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्जति अग्निनादित्यं प्रातः सह यावदहोरात्रे भवतः तावदस्य लोकस्य नार्तिर्न ऋषिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैन देवं वेद यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीरामचन्द्रः श्रितपारिजातः समस्तकल्याण गुणाभिरामः सीतामुख अम्बोरुह चञ्चरीको निरन्तरम् मङ्गलमातनोतु राजीवनेत्राय राघवाय नमो राजीवनेत्राय राघवाय नमो सौजन्य निलयाय जानकीशाय राजीवनेत्राय राघवाय नमो सौजन्य निलयाय जानकीशाय
जानकीशाय राजीवनेत्राय राघवाय नमो नमो। दशरथ तनूजाय ताटकदमनाय दशरथ तनूजाय ताटकदमनाय कुसिकसंभवय गोपनाय दशरथ तनूजाय ताटकदमनाय कुसिकसंभवय गोपनाय पशुपति महाधनुर्भञ्जनाय नमो पशुपति महाधनुर्भञ्जनाय नमो विशद भार्गव राम विजयकरणाय पशुपति महाधनुर्भञ्जनाय नमो विशद भार्गव राम विजयकरणाय राजीवनेत्राय राघवाय नमो सौजन्यनिलयाय जानकीशाय राजीवनेत्राय राघवाय नमो नमो। रावणाय संयमिनाथ वरदाय रावणाय संयमिनाथ वरदाय अतुलित अयोध्या पुराधिपाय रावणाय संयमिनाथ वरदाय अतुलित अयोध्या पुराधिपाय हितकर श्री वेंकटेश्वराय वेंकटेश्वराय हितकर श्री वेंकटेश्वराय नमो विततवारिलिपाटि वीररामाय हितकर श्री वेंकटेश्वराय नमो विततवारिलिपाटि वीररामाय राजीवनेत्राय राघवाय नमो सौजन्यनिलयाय जानकीशाय राजीवनेत्राय राघवाय नमो सौजन्यनिलयाय जानकीशाय राजीवनेत्राय राघवाय नमो राघवाय नमो राघवाय नमो नमो।
జగజ్జాలపాలం వందే వెంకటేశనాదం జగజ్జాలపాలం వందే శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే వందే శంఖచక్రవరద పాణిం అంగవస్త్రధారీం శంఖచక్రవరద పాణిం అంగవస్త్రధారీం శంఖచక్రవరద పాణిం అంగవస్త్రధారీం శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే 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 పంకజపద పద్మనిత్యం ఇంద్రదేవ వంద్యచరణ పంకజపద పద్మనిత్యం ఇంద్రదేవ వంద్యచరణం మంగళ గోవింద స్మరణ సాలిగ్రామ మాలాభరణ మంగళ గోవింద స్మరణ సాలిగ్రామ మాలాభరణం సప్తగిరి వాసం సప్తగిరివాసం సర్వలోక శరణ్యం సప్తగిరివాసం సర్వలోక శరణ్యం సర్వరూపవేశం సర్వరోగ నివారణం సర్వరూపవేశం సర్వరోగ నివారణ శోభజన సుమనన సుచరిత సుజనన శోభజన సుమనన సుచరిత సుజనన సుగౌరి సేవ్య వెంకటేశ నాదం జగజ్జాలపాలం వందే శ్రీ వెంకటేశనాదం జగజ్జాలపాలం వందే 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 వందే
ಯಮುನಾ ತೀರದಿ ಗೋಗಳ ಕಾಯ್ದು ಗೋಪಿಕಾ ಜನಕ್ಕೆಲ್ಲ ವ್ರಜವನೆ ಚರಿಸಿ ಯಮುನಾ ತೀರದಿ ಗೋಗಳ ಕಾಯ್ದು ಗೋಪಿಕಾ ಜನಕ್ಕೆಲ್ಲ ವ್ರಜವನೆ ಚರಿಸಿ ಆನಂದದಿಂದಲಿ ಸ್ವರವೆತ್ತಿ ಕುಣಿಯುತ್ತ ಊದೋ ಮನ ಮೋಹನ ಕೊಳಲೂದೋ ಮನ ಮೋಹನ ಗಂಗಾ ತೀರದಿ ಪ್ರಭುಗಿರಿ ದಾಟಿದ ಕಂಗೊಳಿಸುವ ಜಗದರಸು ಮುರಾರಿ ಗಂಗಾ ತೀರದಿ ಪ್ರಭುಗಿರಿ ದಾಟಿದ ಕಂಗೊಳಿಸುವ ಜಗದರಸು ಮುರಾರಿ ರಂಜಿಸುವೆ ಮೇಘರಂಗ ವಿಠಲ ಕೃಷ್ಣ ಊದೋ ಮನ ಮೋಹನ ರಂಜಿಸುವೆ ಮೇಘರಂಗ ವಿಠಲ ಕೃಷ್ಣ ಊದೋ ಮನ ಮೋಹನ ಕೊಡಲೂದೋ ಮನ ಮೋಹನ ಆಲಿಸುವೆ ಮೇಘ ಶ್ಯಾಮಾಂಗನ ಕೊಳಲೂದೋ ಮನ ಮೋಹನ ಕೊಳಲೂದೋ ಮನ ಮೋಹನ ಏಕೆ ಮಮತೆ ಕೊಟ್ಟು ದಣಿಸುವಿರಂಗ ಏಕೆ ಮಮತೆ ಕೊಟ್ಟು ದಣಿಸುವಿರಂಗ ಈಗ ರೋಣದಿಗೆನ್ನ ಪಾಲಿಸೋ ಕೃಷ್ಣ ಏಕೆ ಮಮತೆ ಕೊಟ್ಟು ದಣಿಸುವಿರಂಗ ನಿನ್ನ ಹಂಬಲಿಸದೆ ಅನ್ಯ ವಿಷಯಗಳಿಗೆನ್ನೊಪ್ಪಿಸುವುದು ನೀತಿಯೇ ನಿನ್ನ ಹಂಬಲಿಸದೆ ಅನ್ಯ ವಿಷಯಗಳಿಗೆನ್ನೊಪ್ಪಿಸುವುದು ನೀತಿಯೇ ಮನ್ನಿಸಿ ದಯದಿ ನೀಯನ್ನ ಪಾಲಿಸು
ಓ